विश्वकोशागारेण द्वाविंशत्युत्तर-द्विसहस्रतमवर्षाय वैश्विकविकासमितौ 9% अपचितिः अनुमानिता। कथितं यत् विश्वस्य देशाः प्रतिसरणसङ्कटे भविष्यन्ति। विश्वकोशागारेण अस्य वर्षस्य कृते भारतस्य विकासमितिः 5.7% अनुमानिता। भारतीयारक्षिकोशागारस्य मौद्रिकनीतिसमितेः उपवेशनमद्य। राज्यपाल शक्तिकांत दासः महत्वपूर्णान् निर्णयान् उद्घोषयिष्यति। गतोपवेशने निक्षेपमितिः 40%-4% कृतः। राष्ट्रपतिना रामनाथ कोविंदेन यूनाम् उत्थाने उच्चशिक्षा संस्थानां भूमिका महत्वपूर्णा कथिता। केन्द्रीय विश्वविद्यालयानां राष्ट्रीय संस्थानां निदेशकोपवेशनस्य अद्य द्वितीयः दिवसः। उच्चशिक्षा संस्थानां स्थानं शिक्षानुसन्धानोद्योगजगता सह समन्वय विषये विचार विमर्शः। रक्षामन्त्रिणा राजनाथ सिंहेन त्रिदिवसीयायां यात्रायां वियतनाम देशं प्राप्तम्। त्रिदिवसीयायां यात्रायां रक्षामन्त्री वियतनामस्य सर्वोच्च नेतृभिः सह संवादयिष्यति। राजनाथ सिंहः द्वयोः देशयोः रक्षासाहाय्यमपि समीक्षयिष्यति। केन्द्रीय प्रत्यक्षकर विभागेन सीमाशुल्कपरिषदा च अद्य देशे 14 स्थानेषु 240,000 किलोग्राममितं गृहीतमादकपदार्थाः ध्वंसिष्यन्ते। वित्तमन्त्री निर्मला सीतारमणः आभासीय माध्यमेन अवलोकयिष्यति। स्वतन्त्रतायाः अमृत महोत्सवान्तर्गते अभियानमिदं प्रचलति। पंचकुलायां युवक्रीडा महोत्सवस्य चतुर्थ संस्करणे 24 स्वर्णपदकैः सह महाराष्ट्रप्रदेशः प्रथमे स्थाने, हरियाणा 23 स्वर्णपदकैः सह द्वितीये स्थाने। महाराष्ट्रस्य संयुक्ता काले इत्यनया सांगीतिक काव्य क्रीडायां 5 स्वर्णपदकानि विजितानि। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। भारतीय रिजर्व बैंकस्य मौद्रिकनीतिसमितेः उपवेशनम् अद्य सम्पन्नं भविष्यति। राज्यपालः शक्तिकांत दासः महत्वपूर्णनिर्णयानां घोषणां करिष्यति। भारतीय रिजर्व बैंकेन गतमासे अपि अकस्मात् रेपो दर अर्थात् निक्षेपमितौ अपि च स्थिरनिधेः आरक्षितानुपाते वृद्धिं सम्पाद्य आश्चर्यं प्रकटितम्। निक्षेपमितिं 0.40% वर्धयित्वा 4.40% कृतमासीत्। तत्रैव स्थिरनिधेः आरक्षितानुपाते अपि 0.50% वृद्धिः कृतमासीत्। राष्ट्रपतिना रामनाथ कोविंदेन यूनाम् उत्थाने उच्चशिक्षासंस्थानां भूमिका महत्वपूर्णा कथिता। राष्ट्रपतिः देशे शोधनावचारणयोः संस्कृतेः विकासाय बलं प्राददात्। राष्ट्रपति रामनाथ कोविंदः मंगलवासरे राष्ट्रपतिभवने द्विदिवसीयाम् आगन्तुकसङ्गोष्ठीं समुद्घाटयत्। अस्मिन्नुपवेशने देशस्य सर्वेषां केन्द्रीयोच्चशिक्षणसंस्थानां प्रमुखाः सन्ति। अस्मिन्नवसरे आगन्तुकपुरस्काराः अपि प्रदत्ताः। उपवेशनस्य द्वितीये दिवसे अद्य उच्चशिक्षासंस्थानां स्थानं शिक्षानुसन्धानोद्योगजगता सह समन्वयविषये विचारविमर्शः विधास्यते। रक्षामन्त्री राजनाथ सिंहः द्विपक्षीय व्यापकरणनीतिं दृढीकर्तुं वियतनाम देशस्य त्रिदिवसीयायां यात्रायां भविष्यति। हेनोई देशे दिवंगतस्य राष्ट्रपते हो ची मिन्हस्य समाधिस्थले श्रद्धाञ्जलिं समर्प्य स्वीयां यात्रां प्रारप्स्यति। रक्षामन्त्री राजनाथ सिंहः जनरल फान वान गियांगेन सह द्विपक्षीयां वार्तां विधास्यति, यस्यां द्वयोः देशयोः मन्त्रिणौ रक्षासाहाय्यं समीक्षिष्यतः। मन्त्रिणौ क्षेत्रीय वैश्विक प्रकरणेषु अपि संवादयिष्यतः। राजनाथ सिंहः नाह ट्रांग इत्यस्मिन् क्षेत्रे वियतनामस्य प्रशिक्षणसंस्थानामपि यात्रां करिष्यति। विश्वकोशागारेण मुद्रास्फीत्या विभीषिकया सेवासु न्यूनतां परिलक्ष्य 2022-2023 वैश्विकविकासमितौ 9%-2% अपचितिः अनुमानिता। कथितं यत् विश्वस्य देशाः प्रतिसरणसङ्कटे भविष्यन्ति।
विश्वकोशागारेण अस्य वर्षस्य कृते भारतस्य विकासमितौ अपचितिः अनुमानिता। 5.7% संभावना अपि प्रकटिता। केन्द्रीय वित्तमन्त्री निर्मला सीतारमणः अद्य नवदिल्ल्याम् आर्थिकप्रकरणानां विभागस्य आइकॉनिक वीक इति समारोहे भागग्रहणं करिष्यति। तत्र हि केन्द्रीया प्रत्यक्षकरविभागेन सीमाशुल्कपरिषदा च अद्य देशे 14 स्थानेषु 42,000 किलोग्राममितं गृहीतमादकपदार्थाः ध्वंसिष्यन्ते। यस्य वित्तमन्त्री निर्मला सीतारमणः आभासीयमाध्यमेन अवलोकनमपि करिष्यति। सममेव वित्तमन्त्री स्वतन्त्रतायाः अमृतमहोत्सवस्य कार्यक्रमान्तर्गतं समारोहसमये बाह्यसाहाय्यप्राप्तपरियोजनासु आधृतस्य एकस्य लघुचलच्चित्रस्य सहयोगात् समृद्धिः इत्यस्य विमोचनं शुभारम्भं च करिष्यति। भारतदेशे प्रथमवारं राष्ट्रियवायुक्रीडानीति प्रख्यापिता। अस्याः उद्देश्यं भारतं 30-उत्तर-2000 वर्षपर्यन्तं वायुक्रीडाकेन्द्ररूपेण स्थापनमस्ति। अस्य प्रयोजनस्य कृते भारते वायुक्रीडा महासंघस्य विरचनमपि विधास्यते। वायवीयक्रीडकेभ्यः नियमानां सुविधानां च विकासाय आगामिवर्षेषु लक्षोत्तराः आजीविका अवसराः अपि सृजिताः भविष्यन्ति। अस्य नेतृत्वम् उड्डयनमन्त्रालयस्य सचिवः करिष्यति। Today we are releasing the National Air Sports Policy 2022, and this is after much research, after much consultation, and on the basis of a great resolve that we have come forward to you with this new architecture. And the air sports arena is one such area which has the ability to transform into a huge industry. भारते वायुक्रीडा क्षेत्रे नैकाः संभावनाः सन्ति। नागरिकोड्डयनमन्त्रिणा ज्योतिरादित्य सिन्धिया अनेन गतदिवसे नीतिरियं प्रख्यापिता। तेन कथितं यत् महत् शोधनानन्तरम् अस्याः विरचनम् अभवत्। सम्प्रति अस्मिन् 11 क्रीडानाम् अन्तर्भवनं विहितम्। India, the revenue is roughly about 80 to 100 crores from air sports, with roughly about 5,000 odd air sports practitioners. पर हमारी विचारधारा में ये रेवेन्यू पोटेंशियल 10 गुना हो सकता है. वी कैन गो फ्रॉम 80 to 100 crores to 8,000 to 10,000 crores. We can grow from the 5,000 odd to almost 100,000 direct jobs. केंद्रीय मंत्री डॉक्टर जितेंद्र सिंहः भारतीय प्राशासनिक सेवा परीक्षायाः 21-2000 धौर्येण भारतीय प्राशासनिक अधिकारिणां सह संवादनम् अकरोत्। सहैव तस्मै सम्मानमपि प्राददात्। तेन भणितं यत् अस्य सत्रस्य अधिकारिणः 25-30 वर्षपर्यन्तं सक्रियरूपेण स्वाः भूमिकाः सेवाः च प्रदास्यन्ति। यथा प्रधानमन्त्रिणा उक्तं यत् आगामी 25 वर्षावधिः भारतस्य शताब्दी विकासयात्राम् अग्रे नेष्यति। राजस्थानस्य जोधपुर जनपदे पुनरेकवारं साम्प्रदायिक आततिः उत्पन्ना जाता। समुदाययोः मध्ये ग्राविक्षपस्य घटना अभवत्। क्षेत्रे आरक्षिदलानां नियमनम् अस्ति। 3 जनाः निगडिताः आरक्षिदलैः। दिल्ल्यां पश्चिमी जनपदस्य पञ्जाबीबाग मेट्रो स्थानकस्य सुरक्षायां केन्द्रीय औद्योगिक सुरक्षाबलस्य कर्मिभिः एकः यात्री निगडितः, यस्य पार्श्वे 7.2 कोटि रूप्यकाणां वैदेशिकमुद्रा आसीत्। यात्रिणः अभिज्ञानं गोविन्दः लाम्बा किराडी सुलेमान नगर निवासी रूपेण अभवत्। केन्द्रीय औद्योगिक सुरक्षा बलपक्षतः प्राप्त सूचनानुसारम् अन्वीक्षणक्रमे ज्ञातं यत् गोविन्दः लाम्बा ग्रेटर कैलाश स्थिते थाम कूक मध्ये सहायक प्रबंधक रूपेण कार्यं करोति स्म। केन्द्रीय औद्योगिक सुरक्षा बलेन तथा परं मेट्रो रेल प्रशासनं प्रवर्तन निदेशालयं च एतत् सूचना दत्ता। केन्द्रीय गृहमन्त्री अमित शाहः ह्यः नवदेहल्यां राष्ट्रीय जनजातीयानुसन्धान संस्थानस्य उद्घाटनं कृतवान्।
अस्मिन् अवसरे केन्द्रीय जनजातीय कार्यमन्त्री अर्जुन मुण्डा अपि उपस्थितः आसीत्। जनजातीय कार्यमन्त्रालयः स्वतन्त्रतायाः अमृतमहोत्सवान्तर्गतम् आयोजनमेतत् कृतवान्। संस्थानमेतत् देशस्य प्रतिष्ठितानाम् अनुसन्धानसंस्थानैः सह विश्वविद्यालयैः, सङ्घटनैः, स्थानीयनिकायैः अपि च संसाधनकेन्द्रैः सह समन्वयं करिष्यति। तत्रावसरे केन्द्रीय गृहमन्त्री अमित शाहेन उक्तं यत् राष्ट्रीय जनजातीय अनुसन्धानसंस्थानं जनजातीय संस्कृतेः मूलभावनां प्रोत्साहयति, अपि च जनजातीनां पारम्परिकन्यायविषये अनुसन्धानेन सह जनजातिसम्बद्धासु सर्वासु नीतिषु राज्यप्रशासनैः सह समन्वयं स्थापयिष्यति। जनजातीय त्योहारों को एक अलग स्वरूप से आधुनिक स्वरूप देकर इसकी मूल भावनाओं को संजोए रखते हुए लोकप्रिय बनाना, उसको टूरिज्म के उपयोग में लाना, इसका भी आयोजन करेगा। पारंपरिक कानून पर डॉक्यूमेंटेशन और रिसर्च का कार्य करेगा। मोदी जी ने जो कल्पना करी है जनजातीय संग्रहालयों की, इसमें क्या विविधता हो सकती है, इसका रखरखाव, इसका मेंटेनेंस, इस पर भी काम करेगा। और सभी नीतियों के बारे में राज्य सरकारों के साथ समन्वय का काम भी यही अनुसंधान के अंदर करेगा। एक दृष्टि से समग्र जनजातीय समाज के विकास का खाका खींचने का काम ये अनुसंधान के अंदर करने वाला है। अस्मिन् अवसरे केन्द्रीय गृहमन्त्री अमित शाह उक्तवान् यत् पूर्वोत्तरक्षेत्रे केन्द्रप्रशासनेन नैकाः पदक्षेपाः उत्थापिताः। 19 के बाद नॉर्थ ईस्ट के अंदर हमने एक के बाद कई सारे कदम उठाए हैं। इतने सारे ट्राइबल्स जातियों के साथ हमने समझौते करे हैं कि आज लगभग अब सफा नॉर्थ ईस्ट के 66% से ज्यादा क्षेत्र से हम उठा लिए हैं और शांति प्रस्तावित। खेलो इंडिया इति युवा क्रीडा महोत्सवस्य चतुर्थ संस्करणे यूनां क्रीडकानां दृष्टम् उत्कृष्ट प्रदर्शनम्। प्रतियोगितायां महाराष्ट्रप्रदेशः प्रथमे स्थाने विराजते। मंगलवासरे महाराष्ट्रस्य क्रीडकैः सर्वाधिकानि 24 स्वर्णपदकानि विजित्य अंकतालिकायां ते शीर्षस्थाने सन्ति। द्वितीये स्थाने हरियाणाप्रदेशस्य क्रीडकाः सन्ति। हरियाणाप्रदेशस्य क्रीडकैः महाराष्ट्रस्य क्रीडकैः सह स्पर्धायां 23 स्वर्णपदकानि विजितानि। तृतीये स्थाने 12 स्वर्णपदकैः सह मणिपुरराज्यम्, अपि च चतुर्थस्थाने 7 स्वर्णपदकैः सह तमिलनाडुराज्यं वर्तते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।